श्री परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्त भूतानां आदिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। वैशंपायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्ताकं कर्मचन्ता प्राप्नुयुर्मानवः शुभम्। को धर्माः सर्वधर्माणां भवताः परमो मताः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषाः सततोत्थिताः। तमेव चार्चयन् नित्यं भक्त्या पुरुषं व्ययम् ध्यायन् स्तुवन् नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेरच्चेन्दरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययः पिता। यताः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्ययाः पुरुषाः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवाः पुरुषोत्तमः सर्वाः शर्वाः शिवाः स्थाणुर्भूतादिर्निधिरव्ययाः सम्भवो भावनो भर्ता प्रभवाः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टाः स्तविरो ध्रुवाः अग्राह्याः शाश्वताः कृष्णो लोहिताक्षाः प्रतर्दनः प्रभूतस्त्रीककुब्धाम पवित्रं मङ्गलं परम ईशानः प्राणदः प्राणो ज्येष्ठाः श्रेष्ठाः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशाः शरणं शर्व विश्वरेताः प्रजाभवाः अहा संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजाः सर्वेश्वराः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपीरमेयात्मा सर्वयोगविनिः श्रुतः वसुर्वसुमनाः सत्याः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षा सुराध्यक्षो धर्माध्यक्षा कृताकृताः चतुरात्मा चतुर्व्यूवस् चतुर्दंष्ट्रश्चतुर्भुजाः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः
अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्चितः अतीन्द्रः सङ्ग्रहः सर्को धृतात्मा नियमो यमः वैद्यो वैद्याः सदा योगी विरहा माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलाः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यो व्यपुः श्रीमान् मेयात्मा महत्त्रिदृक् महेश्वासो महीभर्ता श्रीनिवासाः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः चिरदमनो हंसाः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहाः सन्धाता सन्धिमान् स्थिराः अजो दुर्मर्षणाः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्याः सत्यपराक्रमः निमिषो निमिषास्त्रग्वी वाचस्पतिरुदारधिः अग्रनिर्ग्रामणि श्रीमान् न्यायो नेता समीरणाः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृताः सम्प्रमर्दनः अहासन्वर्तको वह्निरनीलो धरणीधराः सुप्रसादः प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ताः सत्कृताः साधुर्जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिपिविष्टाः प्रकाशनः ओजस्तेजो द्युतिधराः प्रकाशात्मा प्रतापनः रुद्धाः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः बुद्भव्यभवन्नाथः पवनाः पावनो नलः कामः कामकृत्कान्ता कामाः कामप्रदाः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिद अनन्तजित् इष्टो विशिष्टः शिष्टेष्ठः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युताः प्रथिताः प्राणाः प्राणदो वासवानुजाः अपां निधिरद् अधिष्ठानमप्रमत्ताः प्रतिष्ठितः स्कन्दाः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवाः पुरन्दरः अशोकस्तारणस्तारः शूराः शौरिर्जनेश्वरः अनुकूलाः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भाः शरीरभृत् महद्दिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलाः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरस्सः महीधरो महाभागो वेगवान् मिताशनः उद्भवाः क्षोभणो देवः श्रीगर्भाः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहाः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवाः परद्भिर्हि परमस्पष्टस्तुष्टाः पुष्टाः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः विराः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषाः प्राणाः प्राणदाः प्रणवाः पृथुः हिरण्यगर्भाः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालाः परमेष्टिपरिग्रहाः उग्राः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः
विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णःस्तविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमाः क्षामाः समीहनः यज्ञ इज्जो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञान अनुत्तमः सुव्रताः सुमुखाः सूक्ष्माः सुघोषाः सुखदाः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनाः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसतक्षर अक्षरम अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति नेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्याः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जयाः सत्यसन्धो दाशार्हा सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिर अनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हा स्वाभाव्यो जिता मित्राः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गाः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकागदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेदाः स्वाङ्गोजिताः कृष्णो दृढाः सङ्कर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधाः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदाः दिवि स्पृक्सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिसामा सामगः सामनिर्वाणं भेषजं विशक सन्न्यासकृच्छमाः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः स्रष्टा कुमुदाः कुवलेशयाः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतां वराः श्रीदाः श्रीशाः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधराः श्रीकराः श्रेयाः श्रीमाल्लोकत्रयाश्रयाः स्वक्षाः स्वङ्गाः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंशयः उदीर्णाः सर्वतश्चक्षुरनिशाः शाश्वतस्थिराः भूषयो भूषणो भूतिर्विशोकाः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो अमितविक्रमः कालनेमि निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवाः केशिः हरिः कामदेवः कामपालः कामी कान्ताः कृतागमः अनिर्दिश्य वपुर्विष्णुर्वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्माविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्याः स्तव्यप्रियाः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णाः पुरयिता पुण्यः पूर्णकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदाः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः
सत्कतिः सत्कृतिः सत्ता सद्बुद्धिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासाः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ताः शतमूर्तिः शताननः एकोनैकाः सवाहाकः किं यत्तत्पदम अनुत्तमम लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनागदी विरहा विषमाः शून्यो घृता क्षीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश् चतुर्वेद विदेकपात समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उत्पवाः सुन्दराः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनाः शृङ्गे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदाः कुन्दराः कुन्दः पर्जन्यः पावनो नीलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभाः सुव्रतः सिद्धाः शत्रुजिच्छत्रुतापनः न्यग्रोधो औदुम्बरो अश्वत्थचाणूरान्द्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैदः सप्तवाहनः अमूर्ति अनघोचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कृशाः स्थूलो गुणभृन्निर्गुणो महान् अधृताः स्वधृताः स्वास्याः प्राग्वंशो वंशवर्धनः भारभृतकथितो योगी योगीशः सर्वकामदः आश्रमाः क्षमणाः क्षामाः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्याः सत्यधर्मपरायणः अभिप्रायः प्रियाहोर्ह प्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्याः सविता रविलोचनः अनन्तो हुद्भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोक अधिष्ठान अद्भुतः सनातनतमाः कपिलाः कपीरप्ययाः स्वस्तिदः स्वस्तिकृत्स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्राः कुण्डलीचक्री विक्रम्योर्जितशासनः शब्दतिगाः शब्दसः शिशिराः शर्वरीकराः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयाः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः विरहारक्षणाः सन्तो जीवनाः पर्यवस्थितः अनन्तरूपो अनन्त श्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशाः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगाः सत्पथाचारः प्राणदाः प्रणवाः पणाः प्रमाणं प्राणनिलयाः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगाः भूर्भुवाः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः
वृत्यज्ञकृत्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिक्षः पापनाशनः शङ्खभृन्नन्दकी चक्री शाङ्करधन्वा गदाधराः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुध ॐ नम इति।